दशकम् 31 बलिदर्पणम् प्रीत्या दैत्य तव तनुमः प्रेक्षणात् सर्वदापि त्वामाराध्यन् अजितरचयन् अञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितं विप्रसूनो वदत्वं वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्णकारुण्यपूर्णोऽपि अस्योक्सेगं शयमितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासितत्वं सर्वं देहीदितु निगदिते कस्य हास्यं न वा स्यात् विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेत्यालपत्वां सदृप्यन् यस्मादर्पात् त्रिपद परिपूर्णत्यक्षमक्षेपवादान् बन्धं चासावगमददर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवदे दातु कामे दतोऽयम् दैत्याचर्य तव खलु परीक्षार्थिनः प्रेरणात्तम् मामादेयं हरिरयमिति व्यक्तिमेवाभभाषे याजत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहम् दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यक विन्ध्यावल्या निजदयिदया दत्तपाद्याय तुभ्यम् चित्रं चित्रं सकलमपि स प्रायपयत्तोय पूर्वम् निस्सन्देहं दिदिकुलपदौ त्वय्यशेषार्पणं तत् व्यादत्न्वाने मुमुचुर्ऋषयः सामरा पुष्पवर्षम् दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चै अवृदधवधीकृत्य विश्वार्धभाण्डम् त्वत्पादाग्रं निजपदगदं पुण्डरीकोद्भवोऽसौ कुण्डितो यै असि चादपुनाब्ध्यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते केचरैत्सुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुतरारब्धयुद्धा देवोपेतै भवदनुचरै सङ्गमदाभङ्गमापन् कालात्तोऽयं वसति पुरतो यद्वशात् प्राग्जितास्मैः किं वो युद्धै इति बलिगिराथेदवादालमापुः पाशैर्बद्धं पदगपतिना दैत्यमुच्चैरवादी तार्तित्यीगं दिश मम पदं किं न विश्वेशयोऽसि पादं मूर्ध्नि प्रणय भगवन् इत्यकम्बं वदन्तम् प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवित्वाम् दर्पोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं वच च पुनरित्यन्यगृह्णा बलिं तं विप्रै सन्दानितमकमरः पाहि वादालयेश सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा नारायण अखिल गुरो भगवन् नमस्ते।